षड्विंश सर्गः प्रसक्ताश्रुमुखित्वेवं ब्रुवति जनकात्मजा अधोगतमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्ते तेव शोचति उपावृत्ता किशोरीव विचेष्टन्ति महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमत्याहम् आनीता क्रोशति बलात् राक्षसी वशमापन्ना भर्स्यमाना च दारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमुत्सहे न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विनारामं महारतम् अश्मसारमिदं नूनम् अथवाप्यजरामरं हृदयं मम येनेदं न दुःखेन विशीर्यते दिङ्मामनार्यामसतीं याहं तेन विना कृता मूतमपि जीवामि जीवितं पापजीविका चरणेनापि सव्येन न स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यानं न जानाति नात्मानं नात्मनकुलं यो नृशं सस्वभावेन मां प्रार्थयितुमिच्छति छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वाग्नो प्रदीपिता रावणं नोपदेष्टेयं किं प्रलापेन वश्चिरं ख्यातप्राज्ञकृतज्ञश्च सानुक्रोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्खे मद्भाग्यसंक्षयात् राक्षसानां जनस्थाने सहस्राणि चतुर्दश एकेनैव निरस्ताणि समां किं नाभिपद्यते निरुद्धा रावणेनाहम् अल्पवीर्येण रक्षसा समर्थ खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शना न तु राघवबाणानां गतिरोधो भविष्यति किं तु तत्कारणं येन रामो दृढपराक्रमः रक्षसापहृतां भार्याम् इष्टां यो नाभिपद्यते इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि स तेजस्वी दर्शनां मर्शयिष्यति ऋतेति मां योधिगत्य
राघवाय निवेदयेत्। गृध्रराजोऽपि शरणे रावणेन निपातितः, कृतं कर्म महत्तेन मां तथाभ्यवपद्यत। तिष्ठता रावणवधे वृद्धेनापि जटायुषा, यदि मामिह जानीयात् वर्तमानां हि राघवः। अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसं, निर्दहे च पुरीं लङ्कां, निर्दहे च महोदधिं। रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत्। ततो निहतनाथानां राक्षसीनां गृहे गृहे, यथाहमेवं रुदति तथा भूयो न संशयः। अन्विष्य रक्षसां लङ्कां कुर्याद् राम स लक्ष्मणः। न हि ताभ्यां नृपुर्दृष्टो मुहूर्तमपि जीवति। चिताधूमाकुलपता गृध्रमण्डलमण्डिता, अचिरेणैव कालेन श्मशानसदृशी भवेत्।